नवरात्रीमध्ये जर आपण 9 दिवसामध्ये 16 किंवा 11 पाठ जर श्रीसुक्ताचे केले तर आपल्याला सुख, समृद्धी, ऐश्वर प्राप्त होते। श्रीसुक्ताचा पाठ पूर्व किंवा उत्तर दिशेकडे मुख करून करावा। उत्तर दिशा ही कुबेराची दिशा मानली जाते। आज आपण श्रीसुक्त संस्कृतमध्ये याचे 16 पाठ घेणार आहोत। चला व्हिडिओला सुरुवात करूया। हरि ओम। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मी जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषताम् कां सोऽस्मिता हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिच्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले आर्द्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्मयीं लक्ष्मी जातवेदो म आवह आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मी जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषताम् कां सोऽस्मिता हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिच्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले आर्द्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्मयीं लक्ष्मी जातवेदो म आवह आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मी जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मादेवी जुषतां कां सोऽस्मिता हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे नीचदेवी मातरं श्रियं वासये मे कुले आर्द्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मी जातवेदो म आवह आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मी जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मादेवी जुषतां कां सोऽस्मिता हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे नीचदेवी मातरं श्रियं वासये मे कुले आर्द्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्मयीं लक्ष्मी जातवेदो म आवह आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मी जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मादेवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले आर्द्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषताम्। कां सोऽस्मिता हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले आर्द्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषताम्। कां सोऽस्मिता हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः। उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले। आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आद्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः। उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले। आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आद्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः। लक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शीर्मा देवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आद्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शीर्मा देवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आद्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियां मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आद्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियां मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम् आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं यः सूची प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आद्रां ज्वलन्ती तृप्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपहवये श्रियां मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम्। आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले। आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं। सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं। यः शुचि प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं। सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां। चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं। यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं। श्रियं देवीमुपहवये शिर्मा देवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आद्रां ज्वलन्ती तृप्तं तर्पयन्तीं। पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः। तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः। उपेतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम्। अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम्। ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं। मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम्। आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले। आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं। सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं। यः शुचि प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं। सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां। चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं। यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं। श्रियं देवीमुपहवये शिर्मा देवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आद्रां ज्वलन्ती तृप्तं तर्पयन्तीं। पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः। तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः। उपेतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम्। अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम्। ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं। मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य। मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम्। आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले। आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं। सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं। यः शुचि प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं। सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। हरि ओम्। हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां। चन्द्रां हिरण्यमयीं लक्ष्मी जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं। यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं। श्रियं देवीमुपहवये शीर्मा देवी जुषतां। कां सोऽस्मिता हिरण्यप्राकाराम् आद्रां ज्वलन्ती तृप्तं तर्पयन्तीं। पद्मे स्थितां पद्मवर्णा तामिहोपहवये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीं शरणं प्रपद्मे अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः। तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः। उपेतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम्। अभूतिं समृद्धिं च सर्वादनिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम्। ईश्वरी सर्वभूतानां तामिहोपहवये श्रियं। मनसः काममाकुन्तीं वाचः सत्यं श्रीमहि। पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासये मे कुले मातरं पद्ममालिनीम्। आप्सृजन्तु स्निग्धाति चिक्लितवस मे गृहे। नीचदेवी मातरं श्रियं वासये मे कुले। आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं। सूर्या हिरण्यमयी लक्ष्मी जातवेदो आवह। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देहं पुरुषानहं। यः शुचि प्रयत्वो भूत्वा जुहुयादाज्वमन्वहं। सूक्तं पञ्चदर्शनं च श्रीकामः सततं जपेत्। फलश्रुति। पद्मानने पद्मौरु पद्माक्षि पद्मसम्भवे। तन्मे भजसि पद्माक्षि येन सौख्यमलाभ्ययम्। अश्वदायै गोदायै धनदायै महाधने। धनं मे लभता देवी सर्वकामाच्च देहि मे। पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि। विश्वप्रिये विष्णुमनानुकूले त्वत्पादपद्ममयि सन्धिध्वस्त्व। पुत्रं पौत्रं धनं धान्यं हस्तस्वादिगवेरतं। प्रजानां भवसि माता आयुष्यत्वं करोतु मे। धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसु। धनम् इन्द्रो बृहस्पतिर्वरुन्धनम् अस्तु मे। वैनते सोमं पिबं सोमं पिबतु पुत्रः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्य न लोभो नाशुभामति। भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्। सरसजनिलये सरोजहस्ते धवलतारा शुकगन्धमाल्यशोभे। भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियां। लक्ष्मीं प्रियसखीं देवी नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीवर्चस्वम् आयुष्यम् आरोग्यं मा विदात शोभमानं महीयते। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु इति श्रीसूक्तम्।